नमस्कार जय श्रीराम अध्यात्म सुबोध या चॅनलमध्ये आपले स्वागत मंडळी आज आपण अत्यंत दिव्य व प्रभावी असे नारायण कवच बघणार आहोत मनुष्याच्या मोठ्यातल्या मोठ्या संकटांचा नाश करणारे ग्रहपीडा दूर करणारे व भूत प्रेत पिशाच्य बाधा दूर करणारे तसेच सर्वत्र विजयी करणारे हे नारायण कवच आहे याच्या नित्यानुष्ठानाने मनुष्याचे इहलौकिक व पारलौकिक सर्व मनोरथ निश्चित पूर्ण होतात हे नारायण कवच श्रीमद्भागवतामध्ये स्कंदातील आठव्या अध्यायात येते देवगुरू बृहस्पतींनी देवांचा त्याग केल्यानंतर त्वष्टापुत्र विश्वरूप देवगुरू झाला व त्याने देवराज इंद्राला या नारायण कवचाचा उपदेश केला व हे नारायण कवच इंद्राने धारण केल्याने त्याने असुरांवर विजय प्राप्त करून घेतला व तो त्रैलोक्य लक्ष्मीचा अधिपती झाला आपणही नित्य पठनाद्वारे किंवा श्रवणाद्वारे जर हे नारायण कवच धारण केले तर आपल्याला सुद्धा सर्व शत्रूंचा नाश होऊन उत्तम ऐश्वर्याची प्राप्ती होऊ शकते तर आपण हे नारायण कवच आता बघूया ओम नमो भगवते वासुदेवाय राजो वाच ययागुप्त सहस्राक्ष Sabahan bahahan, saya kan. क्रीडन्नेव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्म नारायणात्मकं यथा तथा इनशतुन् येन गुप्तो जयन् मृधे श्रीशुकौवाच मृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदीहैकमनाश्रुणु विश्वरूप उवाच धौताङ्घ्रिपाणिराच्च म्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्ययेद्भय आगते पादयोर्जानुनोरुर्वो मुखे शिरस्यानुपूर्व्या डोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारन्त मङ्गल्यङ्गुष्ठपर्वसु न्यसेध्रुदय ओङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जा नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडं तं तत् सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपो मूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ् रिपदमापदगेन्द्रपृष्ठे रिचरमासि गदेषु चाप पाशान् दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मुत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु <Sanye> मायाबटु वामनो व्यात् त्रिविक्रमः ख्येवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिशुः प्रभुः पायानृसिंहो नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विने दुर्न्यपतं गर्भाः रक्षत्वसोमाध्वनियज्ञकल्पः स्वदंष्ट्रयो नीतधरो वराहः रामो द्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भदताग्रजोऽस्मान् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथयोगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवाद्धयःशीर्षा मां देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धनवन्तरिर्भगवान्पात्वपथ्याद् द्वन्द्वाद्भयाद्दृषभो निरजितात्मा यज्ञश्च लोकादवताज्जनान्तात् बलोगणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधाद् बुद्धस्तु प्रमादात् कलकेः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्त वेणुः नारायणः प्राह्ण उदात्तशक्तिर्मध्यन्दिने विष्णुररिन्द्रपाणिः ोपराह्णे मधुहोऽग्रधन्वा सायन्त्रिधामावतु माधवो मां देवशे ऋषिकेश उतार्धरात्रे निशीथ एको वतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्म नेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धि दन्दग्ध्यरिसैन्यमाशु कक्षं यथा वात सखो हुताशः गदेश निःस्पर्शन विस्फुलिङ्गे निष्पिण्ढ्य निष्पिण्ढ्य जितप्रियासि भूतग्रहांश्चूर्णय चूर्णयारीन् या त्वं यातु धान पिशाच विप्रग्रहघोरदृश्य ष्टीन् दरेन्द्रविद्रावय कृष्णपुरीतो भीमस्वनो रेहृदयानि कम्पयन् त्वं तिग्मधारासिवरारिसैन्यमीशः प्रयुक्तो मम छिन्दि चिन्दि हरपापचक्षुषाम् यन्नो भयं ग्रहेभ्योऽभूत् केतुभ्यो नृभ्य एव च सरिसृपेभ्यो दंष्ट्रीभ्यो भूतेभ्यो मोहोभ्य एव वा सर्वाण्येतानि भगवन् भगवन्नामरूपास्त्रकीर्तनात् प्रयान्दुसंक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवां स्तोत्र स्थोभछन्दोमयः प्रभुः रक्षत्वशेषः कृच्छ्रेभ्यो विश्वः स्वनामभिः सर्वापद्भ्यो हरेर्नामरूपयानायुधानिनः बुद्धीन्द्रियमनःप्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितस्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिस्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातुः सर्वैस्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षु दिक्षुर्ध्वमधः समन्ता दन्तर्बहिर्भगवान्नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकम् विजेशस्यञ्जसायेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन्द्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनी तस्योपरिविमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतसद्य सविमानो ह्यवाक्षिराः सवालखिल्यवचनादस्थीन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात्काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीम्बुभुजे विनिर्जित्य मृधे सुरान् श्रीमद्भागवते महापुराणे पारमहंस्या संहिता षष्टस्कंधे नारायणवर्मकथनमष्टमहा गोपालकृष्णापणमस्तू मंडळी शुकाचार्य नारायण शेवटी सांगतात की जो मनुष्य याचे नित्यश्रवण अथवा पठन करतो तो सर्व भयापासून मुक्त होतो सर्व प्राणी त्याच्यासमोर नम्र राहतात त्याचप्रमाणे तो त्रिलोकलक्ष्मीचा स्वामी होतो हिंदू धर्माविषयी अशा अनेक गोष्टी जाणून घेण्यासाठी आमच्या चॅनलला जास्तीत जास्त लाईक करा शेअर करा व सबस्क्राईब करा धन्यवाद शुभम भवतू